अथ अष्टपञ्चाशः सर्गः त्रिशङ्कुशापः। ततस्त्रिशङ्कोर्वचनं श्रुत्वा क्रोधसमन्वितं ऋषिपुत्रशतं रामा राजानामिदमब्रवीत्। प्रत्याख्यातो हि दुर्बुद्धे गुरुणा सत्यवादिना तं कथं समतिक्रम्य शाखान्तरमुपेयिवान्। इक्ष्वाकूणां हि सर्वेषां पुरोधा परमागतिः न चातिक्रमितुं शक्यं वचनं सत्यवादिनः। अशक्यमिति चोवाचा वसिष्ठो भगवान् ऋषिः तं वयं वै समाहर्तुं क्रतुं शक्तः कथं तव। बालिशस्त्वं नरश्रेष्ठा गम्यतां स्वपुरं पुनः। याजने भगवान् शक्तस्त्रैलोक्यस्यापि पार्थिव। अवमानं च तत्कर्तुं तस्य शक्यामहे कथं। तेषां तद्वचनं श्रुत्वा क्रोधपर्याकुलाक्षरं स राजा पुनरेवैतानिदं वचनमब्रवीत्। प्रत्याख्यातोऽस्मि गुरुणा गुरुपुत्रैस्तथैव च अन्यां गतिं गमिष्यामि स्वस्तिवोऽस्तु तपोधनाः। ऋषिपुत्रास्तु तच्छ्रुत्वा वाक्यं घोराभिसंहितं शेपुः परमसंक्रुद्धाश्चण्डाला त्वं गमिष्यति। एवमुक्त्वा महात्मानो विविशुस्ते स्वमाश्रमम्। अथ रात्र्यां व्यतीतायां राजा चण्डालतां गतः। नीलवस्त्रधरो नीलः पुरुषोद्वस्तमूर्धजः चित्यमाल्यानुलेपश्च आयसाभरणोऽभवत्। तं दृष्ट्वा मन्त्रिणः सर्वे त्यक्त्वा चण्डालरूपिणं प्राद्रवन् सहिता रामा पौरायेस्यानुगामिनः। एको हि राजा काकुत्स्थः जगामा परमात्मवान्। दह्यमानो दिवारात्रं विश्वामित्रं तपोधनं। विश्वामित्रस्तु तं दृष्ट्वा राजानं विफलीकृतं चण्डालरूपिणं रामा मुनिः कारुण्यमागतः। कारुण्यात् स महातेजा वाक्यं परमधार्मिकः। इदं जगादभद्रन्ते राजानं घोररूपिणं। किमागमनकार्यं ते राजपुत्र महाबल। अयोध्याधिपते वीरा शापश्चण्डालतां गतः। अथा तद्वाक्यमाकर्ण्य राजा चण्डालतां गतः। अब्रवीत् प्राञ्जलिर्वाक्यं वाक्यज्ञो वाक्यकोविदं। प्रत्याख्यातोऽस्मि गुरुणा गुरुपुत्रैस्तथैव च अनवाप्यैव तं कामं मया प्राप्तो विपर्ययः। स शरीरो दिवह्ययामिति मे सौम्यदर्शन। मया चेष्टं कृतशतं तच्छानावाप्यते फलम्। अनृतं नोक्तपूर्वं मे न च वक्ष्ये कदाचन। कृच्छ्रेष्वपि गतः सौम्या क्षत्रधर्मेण ते शपे। यज्ञैर्बहुविधैरिष्टं प्रजाधर्मेण पालिताः। कुर्वश्च महात्मानः शीलवृत्तेन तोषिताः। धर्मे प्रयतमानस्य यज्ञं चाहर्तुमिच्छतः परितोषं न गच्छन्ति गुरवो मुनिपुङ्गव। दैवमेवापरं मन्ये पौरुषं तु निरर्थकं। दैवेनाक्रम्यते सर्वं दैवं हि परमागतिः। तस्य मे परमार्थस्य प्रसादामभिकाङ्क्षतः कर्तुमर्हसि भद्रन्ते दैवोपाहतकर्मणः। नान्यां गतिं गमिष्यामि नान्यः शरणमस्ति मे। दैवं पुरुषकारेण निवर्तयितुमर्हसि। ओं तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे त्रिशङ्कुशापो नाम अष्टपञ्चाशः सर्गः। अथ एकोनषष्टितमः सर्गः। वासिष्ठशापः। उक्तवाक्यं तु राजानं कृपया कुशिकात्मजः अब्रवीन्मधुरं वाक्यं साक्षाच्चण्डालरूपिणम्। ऐक्ष्वाका स्वागतं तेस्तु जानामि त्वं सुधार्मिकं। शरणं ते भविष्यामि मा भैषीर्नृपपुङ्गवः। अहमामन्त्रये सर्वान् महर्षीन् पुण्यकर्मणः। यज्ञसाह्याकरान् राजंस्ततो यक्षसि निर्वृतः। गुरुशापकृतं रूपं यदिदं त्वयि वर्तते अनेन सह रूपेण शरीरो गमिष्यति। हस्तप्राप्तामहं मन्ये स्वर्गं तव नराधिप।
यस्त्वं कौशिकमागम्य शरण्यं शरणागतः एवमुक्त्वा महातेजाः पुत्रान् परमधार्मिकान् व्याधिदेशा महाप्राज्ञान् यज्ञसन्भारकारणात् सर्वान् शिष्यान् समाहूय वाक्यमेतदुवाचः। सर्वान् ऋषिगणान् वत्सा आनयध्वं ममाज्ञया स शिष्या सुहृदश्चैव सर्द्विजः सुबहुश्रुतान् यदन्यो वचनं ब्रूयान् मद्वाक्याबलचोदितः तत्सर्वमखिलेनोक्तं मामख्येयामनादृतं तस्य तद्वचनं श्रुत्वा दिशो जग्मुस्तदाग्नया आजग्मोरथदेशभ्यः सर्वेभ्यो ब्रह्मवादिनः ते च शिष्या समागम्य मुनिं ज्वलिततेजसम् ऊचुश्च वचनं सर्वेषां ब्रह्मवादिनां श्रुत्वा ते वचनं सर्वे समायन्ति द्विजातयः सर्वदेशेषु च गच्छन् वर्जयित्वा महोदयं वासिष्ठं तच्छतं सर्वं क्रोधपर्याकुलाक्षरं यदाह वचनं सर्वं शृणुत्वं मुनिपुङ्गव क्षत्रियो याजको यस्य चण्डालस्य विशेषतः कथं सदसि भोक्तारो हविस्तस्यासुरर्षयः ब्राह्मणा वा महात्मानो भुक्त्वा चाण्डालभोजनं कथं स्वर्गं गमिष्यन्ति विश्वामित्रेण पालिताः एतद्वचनैष्ठुर्यामोजुः संरक्तलोचनाः वासिष्ठा मुनिशार्दूला सर्वे ते समहोदयाः तेषां तद्वचनं श्रुत्वा सर्वेषां मुनिपुङ्गवः क्रोधसंरक्तनयनः सरोषमिदमब्रवीत् ये दोषाद्यन्त्यदुष्टं मां तप उग्रं समास्थितं भस्मीभूतदुरात्मानो भविष्यन्ति न संशयः अद्य ते कालपाशेन नीता वैवस्वतक्षयं सप्तजातिशतान्येव मृतपः सन्तु सर्वशः श्वमांसनियताहारा मुष्टिका नाम निर्घृणाः विकृताश्च विरूपाश्च लोकानानुचरन्ति विमान् महोदयश्च दुर्बुद्धिर्मामदुष्यं ह्यदोषयत् दोषितः सर्वलोकेषु निषादत्वं गमिष्यति प्राणातिपातनिरतो निरनुक्रोशतां गतः दीर्घकालं मम क्रोधात् दुर्गतिं वर्तयिष्यति एतावद्दुक्त्वा वचनं विश्वामित्रो महातपाः विररामा महातेजा ऋषिमध्ये महामुनिः। ॐ तत्सत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे वासिष्ठशापो नाम 59तमः सर्गः। अथ 60तमः सर्गः। त्रिशङ्कुस्वर्गः। तपोबलहतान् कृत्वा वासिष्ठान् स्वमहोदयान् ऋषिमध्ये महातेजा विश्वामित्रोऽभ्यभाषत अयमिक्ष्वाकुदायादः त्रिशङ्कुरिति विश्रुतः धर्मिष्ठश्च वदान्यश्च मां चैव शरणं गतः स्वेनानेन शरीरेण देवलोकजिगीषया यथायं शरीरेण स्वर्गलोकं गमिष्यति तथा प्रवर्त्यतां यज्ञो भवद्भिश्च मया सह विश्वामित्रवच श्रुत्वा सर्व एव महर्षयः ऊचुः समेत्यासहिता धर्मज्ञा धर्मसंहितम् अयं कुक्षिकधायादो मुनिः परमकोपनः यदाह वचनं सम्यक् एतत्कार्यं न संशयः अग्निकल्पो हि भगवान् शापं दास्यति रोषितः तस्मात् प्रवर्त्यतां यज्ञः सशरीरो यथा दिवं गच्छेदिक्ष्वाकुदायादो विश्वामित्रस्य तेजसा तथा प्रवर्त्यतां यज्ञः सर्वे समधितिष्ठत एवमुक्त्वा महर्षयश्चक्रुस्तास्ता क्रियास्तदा याजकश्च महातेजा विश्वामित्रो भवत्क्रतौ ऋत्विजश्चानुपूर्व्येण मन्त्रवन्मन्त्रकोविदाः चक्रुः सर्वाणि कार्याणि यथाकल्पं यथाविधि ततः कालेन महता विश्वामित्रो महातपाः
चकारावाहनं तत्र भागार्थं सर्वदेवताः नाभ्यागमं सदाहूता भागार्थं सर्वदेवताः ततः क्रोधसमाविष्टो विश्वामित्रो महामुनिः स्रुवमुद्यम्य सक्रोधास्त्रिशङ्कुमिदमब्रवीत् पश्य मे तपसो वीर्यं स्वार्जितस्य नरेश्वर एष त्वां सशरीरेण नयामि स्वर्गमोजसा दुष्प्रापं स्वशरीरेण दिवं गच्छ नराधिप स्वार्जितं किञ्चिदप्यस्ति मया हि तपसः फलं राजन् स्वतेजसा तस्या सशरीरो दिवं व्रज उक्तवाक्ये मुनौ तस्मिन् सशरीरो नरेश्वरः दिवं जगाम काकुत्स्था मुनीनां पश्यतां तदा देवलोकगतं दृष्ट्वा त्रिशङ्कुं पाकशासनः सह सर्वैः सुरगणैः हृदं वचनमब्रवीत् त्रिशङ्को गच्छ भूयस्त्वं नासीक् स्वर्गकृतालयः गुरुशापहतो मूढा पत भूमिर्मवाख्यरा एवमुक्तो महेन्द्रेण त्रिशङ्कुरुपतत्पर पुनः विक्रोशामानस्रासीति विश्वामित्रं तपोधनं तच्छ्रुत्वा वचनं तस्या क्रोशमानस्य कौशिकः क्रोधमाहारयत्तीव्रं तिष्ठ तिष्ठेति चाब्रवीत् ऋषिमध्ये स तेजस्वी प्रजापतिरिवापरः सृजन् मार्गस्थान् सप्तर्षीन् परान् पुनः नक्षत्रमालामपरानुपसृजत् क्रोधमूर्छितः दक्षिणां दिशमास्थाय मुनिमध्ये महातपाः सृष्ट्वा नक्षत्रवंशं च क्रोधेन कलुषीकृतः अन्यमिन्द्रं करिष्यामि लोको वा स्यादनिन्द्रकः दैवतान्यपि सक्रोधात् स्रष्टुं समुपचक्रमे ततः परमसम्भ्रान्ताः सर्षिसङ्घासुरासुराः विश्वामित्रं महात्मानं ऊचुस्सानुनयं वचः अयं राजा महाभागा गुरुशापपरीक्षतः सशरीरो दिवं यातुं नार्हत्येव तपोधन तेषां तद्वचनं श्रुत्वा देवानां मुनिपुङ्गवः अब्रवीत् सुमहद्वाक्यं कौशिकः सर्वदेवताः सशरीरस्य भद्रं वस्त्रिशङ्कोरस्य भूपतेः आरोहणं प्रतिज्ञायानानृतं कर्तुमुत्स्यहे स्वर्गोऽस्तु सशरीरस्य त्रिशङ्कोरस्य शाश्वतः नक्षत्राणि च सर्वाणि मामकानि ध्रुवाण्यथा यावल्लोका धरिष्यन्ति तिष्ठन्त्वेतानि सर्वशः मत्कृतानि सुराः सर्वे तदनुज्ञातुमर्हथ एवमुक्तासुराः सर्वे प्रत्योचुर्मुनिपुङ्गवम् एवं भवतु भद्रन्ते तिष्ठं त्वेतानि सर्वशः गगने तान्यनेकानि वैश्वानरपथाद् बहिः नक्षत्राणि मुनिश्रेष्ठा तेषु ज्योतिषु जाज्वलन् अवाक्यारास्त्रिशङ्कुश्चातिष्ठत्वामरसंनिभः अनुयास्यन्ति चैतानि ज्योतिषीं नृपसत्तमं कृतार्थं कीर्तिमन्तं च स्वर्गलोकगतं तथा विश्वामित्रस्तु धर्मात्मा सर्वदेवैरभीष्टतः ऋषिमध्ये महातेजा बाढमित्येव देवताः ततो देवा महात्मानो मुनयश्च तपोधनाः जग्मुर्यथागतं सर्वे यज्ञस्यान्ते नरोत्तमा तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे त्रिशङ्कुस्वर्गो नाम षष्टितमः सर्गः।